जय श्री कृष्ण. This video is for गीता Olympiad 2025. 10वा अध्याय, श्लोक क्रमांक 6 ते 10. अनुजा जयंत पिंगळे. वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुं. महर्षयः सप्त पूर्वे चत्वारो मनवस्तथा मद्भावा मानसा जाता येषाल्लोक इमाः प्रजाः. महर्षयः सप्त पूर्वे चत्वारो मनवस्तथा मद्भावा मानसा जाता येषाल्लोक इमाः प्रजाः. एतां विभूतियोगैश्च मम यो वेत्ति तत्त्वतः सोऽविकम्पेन योगेन युज्यते नात्र संशयः. एतां विभूतियोगैश्च मम यो वेत्ति तत्त्वतः सोऽविकम्पेन योगेन युज्यते नात्र संशयः. अहं सर्वस्य प्रभवो मत्तः सर्वं प्रवर्तते इति मत्वा भजन्ते मां बुधा भावसमन्विताः. अहं सर्वस्य प्रभवो मत्तः सर्वं प्रवर्तते इति मत्वा भजन्ते मां बुधा भावसमन्विताः. मच्चित्ता मद्गतः प्राणा बोधयन्तः परस्परं कथयन्तश्च मान्नित्यं तुष्यन्ति च रमन्ति च. मच्चित्ता मद्गतः प्राणा बोधयन्तः परस्परं कथयन्तश्च मान्नित्यं तुष्यन्ति च रमन्ति च. तेषां सततयुक्तानां
भजतां प्रीतिपूर्वकं ददामि बुद्धियोगं येन मामुपयान्ति ते तेषां सततयुक्तानां भजतां प्रीतिपूर्वकं ददामि बुद्धियोगं येन मामुपयान्ति ते योगेशं सच्चिदानन्दं वासुदेवं व्रजप्रियं धर्मसंस्थापकं वीरं कृष्णं वन्दे जगद्गुरुं जय श्री कृष्ण।